आचम्य प्राणानायम्य देशकालौ संकीर्त्य संकल्पं कृत्वा अथ ध्यानम् काषाय वस्त्रं करदण्डधारिणं कमण्डलुं पद्मकर्णशङ्खं चक्रं गदाभूषितभूषणाढ्यं श्रीपादराजं शरणं प्रपद्ये। श्रीगुरुदत्तात्रेयदेवतेभ्यो नमः। ध्यायामि आवाहनं समर्पयामि रम्यं सुशोभनं दिव्यं सर्वसौख्यकरं शुभम् आसनं च मया दत्तं गृहाण परमेश्वर। ओं भूर्भुवः स्वः। श्री सद्गुरुदत्तात्रेयदेवतेभ्यो नमः। आसनार्थयक्षतां समर्पयामि उष्णोदकं निर्मलं च सर्वसौगन्ध्यसंयुतं पादप्रक्षालनार्थाय दत्तं ते प्रतिगृह्यताम्। ओं भूर्भुवः स्वः। श्रीगुरुदत्तात्रेयदेवतेभ्यो नमो नमः। पादयोः पाद्यं समर्पयामि ताम्रपात्रे स्थितं तोयं गन्धपुष्पफलान्वितं सहिरण्यं ददाम्यर्घ्यं गृहाण परमेश्वर। ओं भूर्भुवः स्वः। श्रीगुरुदत्तात्रेयदेवतेभ्यो नमः। हस्तयोः अर्घ्यं समर्पयामि सर्वतीर्थसमायुक्तं सुगन्धे निर्मलं जलम् आचम्यतां मया दत्तं गृहाण परमेश्वर। ओं भूर्भुवः स्वः। श्रीगुरुदत्तात्रेयदेवतेभ्यो नमः। मुखे आचमनीयं समर्पयामि सर्वांगेषु स्नानीयं समर्पयामि ओं पञ्चनद्याः सरस्वतीमपेयन्ति सस्रोतसः सरस्वती तु पञ्चधासो देशे भवत्सरित पञ्चामृतं मया नीतं पयोदधिकृतं मधु शर्करा सह संयुक्तं स्नानार्थं प्रतिगृह्यताम्। ओं भूर्भुवः स्वः। श्रीगुरुदत्तात्रेयदेवतेभ्यो नमः। पञ्चामृतस्नानं समर्पयामि पञ्चामृतस्नानान्तरेण सशुद्धोदकस्नानं समर्पयामि आचमनीयं समर्पयामि गन्धोदकस्नानं मलयाचलसम्भूतं चन्दनागरुसम्भवं चन्दनं देवदेवेश स्नानार्थं प्रतिगृह्यताम्। ॐ भूर्भुवः स्वः। श्रीगुरुदत्तात्रेयदेवतेभ्यो नमः। गन्धोदकस्नानं समर्पयामि गन्धोदकस्नानान्तरेण उद्वर्तनस्नानं समर्पयामि उद्वर्तनस्नानान्तरेण सशुद्धोदकस्नानं समर्पयामि आचमनीयं समर्पयामि सर्वोपचारार्थं गन्धाक्षतपुष्पाणि समर्पयामि स्थापितधूपमाग्रापयामि दीपं दर्शयामि नैवेद्यं निवेदयामि सत्यं त्वर्तेन परिषिञ्चामि धेनुमुद्रां प्रदर्श। ओं प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा सत्यं पूर्णब्रह्मणे नमः। श्रीगुरुदत्तात्रेयदेवतेभ्यो नमः। नैवेद्यं निवेदयामि नैवेद्यमध्ये पानीयं समर्पयामि हस्तप्रक्षालनं समर्पयामि मुखप्रक्षालनं समर्पयामि करोद्वर्तनार्थे चन्दनं समर्पयामि मुखवासार्थे वीडापुगीफलताम्बूलद्रव्यदक्षिणां समर्पयामि। ओं भ्रातृपुत्राय विद्महे अनसूयानन्दनाय धीमहि तन्नो दत्त प्रचोदयात्। मंत्रपुष्पाञ्जलिं समर्पयामि नमस्कारं करोमि अनेन पञ्चामृतपूजनेन श्रीगुरुदत्तात्रेयदेवता प्रियतां मम। निर्माल्यं वन्दनपूर्वक उत्तरे विसृज्य अभिषेकं समारभेत। हरिः ओम। सहस्रशिरेखापुरुखाः सहस्राक्षाः सहस्रपाद सभूमिगो सर्वस्फृतवात्यतिष्ठद्दशाङ्गुलम् पुरुख एवेदग्गो सर्वं जद्भूतञ्जच्च भाव्यम् पूतामृततपस्येषा नो जदन्नेनातिरोहति एतावानस्य महिमा तोज्जायांश्च पुरुखः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवे त्रिपादूर्ध्व उदयत्पुरुखः पादोऽस्येहा भवत् पुनः ततो विघवं व्यक्रामच्छाशनानशने अभि ततो विराड जायत विराजो अधिपुरुखः स जातो अत्यर्चत पश्चाद्भूमिमतो पुरः तस्माद्यज्ञात् सर्वहूताः संभृतं प्रेमदाज्यं पशुस्तांश्चक्रे वायव्यानारण्या ग्राम्याश्च जे तस्माद्यज्ञात् सर्वहूतरेचाः सामाञ्जनिरे छन्दाग्गुसिजनिरे तस्माद्यडुस्तस्मादजायत तस्मादशवा अजायन्त जे केचो भयादतः
गावो हजनी रे तस्मात्जाता अजावया तंजन्यं बरैक प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्या रेखयश्च जे जत्पुरुखं यददुः कतिधाव्यकल्पयन्न मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरु तदस्य अर्धवैश्याः पदभ्याग्भूशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुष्टप्राणश्च मुखाद्निरजायत नाभ्या आसीदन्तर्षगोशीर्ष्णोद्यौः समावर्तत पदभ्यां भूमिर्दिशः श्रोत्रात् तथा लोकाम् अकल्पयन् यत्पुरुखेन हविखा देवाज्ञमतन्वत वसन्तोऽस्यासीदाज्यङ्ग्रीक्ष्मैद्मः शरद्धभिः सप्तास्यासन् परिधयश्रीः सप्तसमिधाः कृताः देवाज्ञन्तन्वाना अवध्नन् पुरुखं पशुं वा जज्ञेन यजन्त देवास्तानि धर्माणि प्रथमान्यासन्न देहनाकं महिमानः सचन्दर्तर पूर्वे साध्याः सन्ति देवाः अद्याः संवृताः पृथिव्यैरसाच्च विश्वकर्मणः समवर्ततग्रे तस्य त्वष्टाभिरदद्रूपमेति तन्वर्त्यस्य देवत्वमाजानमग्रे वेदाहमेदं पुरुखं महान्तमाद्यवर्णन्तमसः परस्ताद तमेव व्यदित्वादि मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन्न दस्तुर्भुवनानि विश्वा जो देवेभ्य आदपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तद्ब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात्स्य देवा असन्वशे श्रेष्ठते लक्ष्मीश्च पत्न्या वहो रात्रे पार्श्वे नक्षत्राणि रूपं श्विणौ व्यात्तम् इष्णन्निखानामं महिखान सर्वलोकं महिखान ॐ सर्वेखां वाऐकवेदाना गुरुसोरत्साम सर्वेखामय वेदिनमद्वेदाना गुरुसेना विकिञ्चति अमृताभिषेकोऽस्तु श्रीगुरुदत्तात्रदेवतेभ्यो नमः अभिषेकस्नानं समर्पयामि अभिषेकस्नानान्तरेण वस्त्रेण प्रमुज्य पीठे संस्थाप्य प्रतिष्ठापनार्थे अक्षतान् समर्पयामि वस्त्राभरणार्थे अक्षतान् समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यत्सहजं पुरस्तात् आयुष्यमग्र्यं प्रतिमुञ्ज शुभ्रं यज्ञोपवीतं बलमस्तु तेजः ॐ भूर्भुवः स्वः श्रीगुरुदत्तात्रदेवतेभ्यो नमः यज्ञोपवीतं समर्पयामि वस्त्रोपवस्त्रं समर्पयामि श्रीखंडम चंदनम दिव्यं गंधाढ्यं सुमनोहरं विलेपनम सुरश्रेष्ठ चंदनम प्रतिगृह्यतां श्रीगुरुदत्तात्रदेवतेभ्यो नमः चंदनम समर्पयामि चंदनोपरि अक्षतां च समर्पयामि माल्यादीनि सुगंधीनि मालत्यादीनि वै प्रभो मया रुदानि पूजार्थं पुष्पाणिं प्रतिगृह्यतां श्रीगुरुदत्तात्रदेवतेभ्यो नमः पुष्पं समर्पयामि वनस्पतिरसोद्भूतो गन्धाढ्यो गन्धोत्तमः आग्रेयसर्वदेवानां धूपोऽयं प्रतिगृह्यतां स्थापितधूपमाग्रापयामि दीपं दर्शयामि नैवेद्यं निवेदयामि सत्यं त्वर्तेन परिषिञ्चामि धेनुमुद्रां प्रदर्श ॐ प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा सत्यं पूर्णब्रह्मणे नमः श्रीगुरुदत्तात्रयदेवतेभ्यो नमः नैवेद्यं निवेदयामि नैवेद्यमध्ये पानीयं समर्पयामि हस्तप्रक्षालनं समर्पयामि मुखप्रक्षालनं समर्पयामि करोद्वर्धनार्थे चन्दनं समर्पयामि मुखवासार्थे वीडापुगीफलताम्बूलद्रव्यदक्षिणां समर्पयामि मन्त्रपुष्पाञ्जलिं समर्पयामि नमस्कारं करोमि।
अथ आरार्दिक्यं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। आरतीशीतलीकरणं वा पुष्पैर्देवतानाम् अभिवन्दनं वा अत्रिपुत्राय विद्महे अनुसूयानन्दनाय धीमहि तन्नो दत्त प्रचोदयात्। मन्त्रपुष्पाञ्जलिं समर्पयामि। अनेन कृताभिषेकाख्येन कर्मणा श्रीभगवान् परमेश्वरप्रियतान् नमः। तत्सद्ब्रह्मार्पणमस्तु।